तत्र एकनिमेषम्। व्याकरण अध्ययनस्य प्रयोजनानि प्रतिपाद्य इदानीं एतदपि अभवत्। अथर्वणां विरसानोऽभवत् तदेकं यस्। तर्हि वयम् अग्रे विषयम् अनुसरामः। तत्र पूर्वोक्तप्रकारेण त्रयोविंशतिकारिकातः आरभ्य पुनः कदा पर्यन्तमिति उक्तं मया नवविंशतिकारिकापर्यन्तं 29th कारिकापर्यन्तं शब्दनित्यता व्याकरणस्य कारणम् अथवा व्याकरणनिर्माणस्य कारणं व्याकरणरचनायाः कारणं हेतुः शब्दनित्यता इति विषयः अस्ति। तर्हि तस्मिन् विषये इदानीम् एकैकं वयं पश्यामः। तत्र प्रथमः विषयः अस्ति नित्या शब्दार्थसम्बन्धाः तत्राम्नाता महर्षिभिः इति अस्ति। तर्हि तत्र सूत्राणां सानुतन्त्राणां भाष्याणां च प्रणेतृभिः इति तत्र विषयः। तर्हि तस्मिन् विषये वयं तद्दिने किञ्चित् चर्चां कृतवन्तः, अथवा एतस्य किञ्चित् विवरणम् अहम् अल्पं विवरणम् अथवा स्वल्पं विवरणम् अहं तद्दिने दत्तवान्। किञ्चित् इतोपि विवरणं कृत्वा वयम् अग्रे गच्छामः। तर्हि अत्र विषयः एवमस्ति, शब्दस्य नित्यत्वं प्रतिपादयति। शब्दः नित्यः, अनन्तरं तस्य अर्थोऽपि नित्यः, तयोः सम्बन्धः अपि नित्यः इति एतस्य नित्यत्वं प्रतिपादयति। तर्हि नित्यत्वं प्रतिपादयितुम् इयं कारिका आरब्धा अत्र। तत्र वयं पूर्वमेव वयं दृष्टवन्तः सूत्राणाम् इत्युक्ते व्याकरणसूत्राणां प्रणेता महर्षि पाणिनिः। तदनन्तरं पुनः किमुक्तं, यत्र व्याकरणशास्त्रे सूत्राणाम् अनुतन्त्राणाम् इत्युक्ते वार्तिकानाम् इति मया प्रतिपादितं। भाष्याणाम् इति उक्तं। भाष्याणाम् इत्युक्ते तत्र भाष्यं बहुविधं नास्ति, एकमेव अस्ति भाष्यं। तथापि तत्र आचार्यः तत्र आदरार्थकं तत्र भाष्याणाम् इति बहुवचने प्रयोगं कृतवान् इत्यपि अहम् उक्तवान्। तर्हि यत्र व्याकरणशास्त्रे सूत्राणाम् अनुतन्त्राणां भाष्याणां च प्रणेतृभिः किमुक्तं, प्रणेतृभिः महर्षिभिः शब्दार्थसम्बन्धाः नित्याः समाम्नाताः। शब्दार्थसम्बन्धाः नित्याः इति तत्र प्रतिपादितवन्तः इति सर्वैः ऋषिभिः तदैव कथितम् इति तत्र उक्तमस्ति। एकनिमेषः। सामान्यार्थः मया प्रतिपादितः, मध्ये दूरवाणी आगता मम। एतस्य किञ्चित् वयम् अग्रे पश्यामः। तत्र महाभाष्यस्य पस्पशान्निके एकं वार्तिकमस्ति। तदेवमस्ति, सिद्धे शब्दार्थसम्बन्धे इति। तद् वस्तुतः एतेन सह अस्माभिः पठनीयम्। सिद्धे शब्दार्थसम्बन्धे इत्यत्र सिद्धशब्दस्य नित्यपर्यायवाची इति अर्थः उक्तः। भाष्यकारः सिद्धे शब्दार्थसम्बन्धे इत्यनेन
तत्र उक्त्वा तत्र समर्थनं कृतवान् शब्दः नित्यः इति। कारण तत्र चर्चायां सिद्धशब्दस्य कः पदार्थः इति। तर्हि तत्र आचार्यः वदति सिद्धशब्दस्य कः पदार्थः नित्यपर्यायवाची सिद्धशब्दः इति। तत्र सः सिद्धशब्दः तत्र प्रयुक्तः महाभाष्ये, अत्र नित्यशब्दः प्रयुक्तः। इत्युक्ते महाभाष्यस्य सिद्धशब्दस्यैव प्रयोगः अत्र नित्याः इत्यनेन प्रयुक्तः। तर्हि नित्य इति शब्दस्य तत्र सिद्ध इति शब्दस्य नित्य इत्यर्थः इति महाभाष्ये। तदनन्तरं पुनः तत्र चर्चा अस्ति। सिद्धशब्दः केवलं नित्ये एव न भवति, परन्तु कार्ये अपि भवति। नित्यम् इत्युक्ते यद् यद् कदापि नष्टं न भवति इति तत् नित्यं। परन्तु तत्र अनित्यप्रयोगेषु अनित्यम् इत्यर्थे कार्यम् इति शब्दः, कार्यम् इति नित्यं नास्ति। अर्थात् नित्यस्य विपरीतमस्ति, अथवा कार्यप्रतिद्वन्द्वी अस्ति नित्यं, कार्यस्य प्रतिद्वन्द्वी अस्ति नित्यम् इति तत्र वदति सः महाभाष्यकारः। संग्रहग्रन्थे तावत् कार्यप्रतिद्वन्द्वी भावात् मन्यामहे प्रतिद्वन्द्विरूपेण नित्यस्य प्रयोगः कृतः। कुत्र? व्याडिना कृते संग्रहग्रन्थे। व्याडिना कृत संग्रहग्रन्थविषये अहं पूर्वं प्रतिपादितवान्। तर्हि व्याडिना कृते संग्रहग्रन्थे किमुक्तमस्ति? तत्र एवम् उक्तमस्ति, कार्यस्य प्रतिद्वन्द्वी अस्ति नित्यं सिद्धशब्दः। तावत् कार्यप्रतिद्वन्द्वी भावात् मन्यामहे पर्यायवाचिनः ग्रहणमिति। तत्र सिद्धशब्दस्य कार्यशब्दः विपरीतरूपेण उक्तमस्ति। तर्हि एवं तत्र चर्चां कृत्वा महाभाष्यकारः तत्र शब्द अर्थयोः नित्यत्वं, तयोः सम्बन्धस्यापि नित्यत्वं तत्र महाभाष्ये प्रतिपादितमस्ति सिद्धे शब्दार्थसम्बन्धे इति। तत्र पुनः पृषोदरादीनि यथोपदिष्टम् इति पाणिनिसूत्रं। पृषोदरादीनि यथोपदिष्टम् इति तत्र सूत्रेण तत्र आचार्यः पाणिनिः अपि तत्र किम् उक्तमस्ति? अर्थात् एते सर्वे शब्दाः नित्याः इति। तत्र कारणं ये शब्दाः सन्ति, ये शब्दाः नित्याः सन्ति, तान्येव वस्तुतः पृषोदरादिगणे पठिताः इति। पृषोदरादीनि यथोपदिष्टम् इति सूत्रद्वारा किं यथोपदिष्टस्य अत्र दत्तमस्ति, पश्यतु। पश्यतु अत्र अस्ति सूत्रकृता पृषोदरादीनि यथोपदिष्टम् इति सूत्रेण यथोपदिष्टस्य पृषोदरादित्वात् साधुत्वाभ्यनुज्ञात् इत्युक्ते तस्य आशयः तत्र यदा तत्रापि शब्दनित्यता विषये एव तस्यापि आशयः तत्र एतस्य सूत्रस्य आशयः अपि शब्दनित्यता अस्ति। कारण ये शब्दाः नित्यं भवति ते एव तत्र सम्बन्धिताः इति तत्र उक्तमस्ति। तदनन्तरं पुनः महाभाष्यकारः अपि एतद् उक्तवान्। एवमेवं वार्तिके अपि एतदेव प्रतिपादितमस्ति। अर्थात् सूत्रेषु, वार्तिकेषु, तदनन्तरं महाभाष्ये च एतत् स्पष्टतया उक्तमस्ति एतस्य वस्तुतः किं नास्ति, अर्थात् एतत् नित्यमस्ति इति। कारणम् एतत् नित्यं नास्ति चेत् व्याकरणशास्त्रमेव अग्रे न चलति। तत्र नित्यत्वं तेन कारणेन तत्र सिद्धमस्ति। तावद् अस्ति तस्मिन् विषये। अनन्तरं एतस्य काचित् व्यवहारनित्यतापि अस्ति। व्यवहारनित्यता इति कथम् इत्युक्ते एवमस्ति, इदानीं वयं यस्मिन् अर्थे यस्य कस्यापि शब्दस्य प्रयोगं कुर्मः, परन्तु सः शब्दः
कदा प्रथमवारं केन प्रयुक्तम् इति वयं न जानीमः। तेन कारणेन इदानीं व्यवहारे ये शब्दाः भवन्ति ते शब्दाः कदा केन कुत्र प्रथमवारं प्रयुक्तम् इति वयं न जानीमः इति कृत्वा तद् वस्तुतः एकया दृष्ट्या तस्यापि व्यवहारनित्यत्वम् अस्ति। तद् व्यवहारनित्यत्वम् इति वयं वदामः तस्य कारणं वयं न जानीमः तत् कदा आरब्धम् इति। तेन कारणेन तद् ईश्वरेच्छा शक्तिः सङ्केतः इत्यादि इत्यादि शब्दैः वयं तत्र प्रतिपादयामः। तत्र एतदेकमस्ति। अनन्तरं शब्दः इति तत्र जाति भवति। कारणं कथं भवति यदा यदा पुरुषः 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 इति वयं वदामः, घटः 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 इति वदामः, तत्र काचित् जाति वर्तते एव। तर्हि शब्दजाति पुनः अर्थजाति इत्यपि नित्यमस्ति। अर्थात् यस्मिन् तत्त्वं न विहन्यते तद् नित्यम् इति अस्ति। यस्मिन् तत्त्वं न विहन्यते अर्थात् यस्मिन् तत्त्वं न नश्यति अर्थात् तस्य निजभावः न नश्यति तद् वस्तुतः न सत्यमस्ति इति। तर्हि तदा शब्दः तस्य अर्थः तदनन्तरं पुनः तयोः सम्बन्धः एतयोः मध्ये एते सर्वे अपि वस्तुतः नित्याः इति। तत्र शब्दस्य अनन्तरम् अर्थस्य च काचित् यदा शब्दः तु नित्यः अनन्तरम् अर्थः अपि नित्यः तयोः सम्बन्धः अपि कथं नित्यः भवति तयोः द्वयोः मध्ये सम्बन्धः भवति कश्चन कार्यकारणसम्बन्धः भवति। अर्थात् कार्यकारणसम्बन्धः कथं भवति तत्र कार्यकारणशब्दस्य एवं भवति यदा किं वदामः तत्र यदा वयं तद् एवं वदति एकः शब्दस्य उच्चारणं करोति अर्थात् वैखरी उच्चारणं करोति चेत् तत् कार्यं तस्य उच्चारणार्थं कारणं शब्दः। तर्हि शब्दः अस्ति इति कृत्वा तस्य उच्चारणं करोति। तदनन्तरं तत्र पुनः कार्यकारणसम्बन्धः जातः तत्र अर्थात् कारणम् अनन्तरं वैखरीरूपेण तस्य कार्यम्। अपरं यः शृणोति सः किं करोति यद् शृणोति तत्र वैखरी कारणम् अनन्तरं तस्य अन्तः तस्य अर्थबोधः भवति तत् कार्यं भवति। तर्हि एवं शब्दार्थयोः मध्ये कश्चन कार्यकारणभावः तु अस्ति एव। कार्यकारणभावः तु तयोः मध्ये भवत्येव। तयोः द्वयोः मध्ये शब्दार्थयोः मध्ये कार्यकारणभावः तु भवति। अथवा वयं किं वदामः बोध्यबोधकभावः इति वयं वक्तुं शक्नुमः। बोध्यबोधकभावः इति कार्यकारणभावः अथवा बोध्यबोधकभावः अथवा प्रकाशकभावः। प्रकाश्यं शब्दः प्रकाशकः स्फोटः प्रकाशकः वैखरी अर्थात् ध्वनिः वैखरी ध्वनिः। तर्हि एवं प्रकाशकसम्बन्धः एवं व्यङ्ग्यव्यञ्जकसम्बन्धः तदपि वक्तुं वयं शक्नुमः। अर्थात् व्यङ्ग्यमिति शब्दः व्यञ्जकमिति ध्वनिः व्यङ्ग्यम् इति व्यञ्जति एवम् एतयोः मध्ये शब्दार्थयोः मध्ये इतरां कश्चन सम्बन्धः भवति। सः सम्बन्धः कीदृशः भवति कार्यकारणसम्बन्धः वा भवतु अथवा बोध्यबोधकभावः इति भवतु प्रकाशकभावः इति भवतु अथवा व्यङ्ग्यव्यञ्जकभावः इत्यपि वा भवतु। एतत् सर्वं तत्र चलति। तर्हि एषः सम्बन्धः अपि अनादि अस्ति। एषः अर्थात् एतस्य शब्दस्य एषः अर्थः इति यः सम्बन्धः अस्ति सः कदा आरभ्य अस्ति सः सम्बन्धः तु कदा आरभ्य अस्ति इति वयं न जानीमः। तद् अनादि अस्ति। तद् अनादि अस्ति इति कृत्वा एषः सम्बन्धः एतयोः द्वयोः मध्ये यः सम्बन्धः भवति सोऽपि अनादि अस्ति इति कृत्वा किं वयं
तेन कारणेन तयोः सम्बन्धः अपि नित्यः अनादि अस्ति वयं न जानीमः तर्हि तेन कारणेन तत्र शास्त्रे एवं वदति किं वदति इत्युक्ते तत्र एकं वाक्यमस्ति खलु किं वाक्यमस्ति एतदस्ति अस्मात् शब्दात् अयमर्थः बोद्धव्यः इति ईश्वरेच्छा इति वदति अस्मात् शब्दात् अयम् अर्थः बोद्धव्यः इति ईश्वरेच्छा इति अर्थात् एतत् सर्वम् ईश्वरेच्छा स एव सङ्केतः इति वैयाकरणाः वदन्ति तर्हि एतयोः मध्येपि किमस्ति एतयोः मध्येपि परस्परपूरकत्वम् अस्ति शब्दार्थयोः तु एवम् शब्दः नित्यः शब्द अर्थः नित्यः अनन्तरं पुनः तयोः सम्बन्धः अपि नित्यः इति तत्र प्रतिपाद्यते तर्हि एवं प्रतिपाद्य तत्र एतावदेव तत्र विवरणं करणीयम् इति अस्ति तर्हि एतावदुक्त्वा पुनः आचार्यः अग्रे व्याकरणशरीरं प्रतिपादयितुम् अष्टपदार्थीरूपं व्याकरणस्वरूपं प्रतिपादयितुम् आरभते अन्यत्र बहु विवरणानि सन्ति तत्सर्वं एवमेव बहु आवश्यकम् इति नास्ति तेन कारणेन किञ्चित् अग्रे एव गच्छामि किञ्चित् दीर्घं विवरणमस्ति अत्र अनन्तरं तत्र बहूनां शास्त्राणां विवरणम् अत्र दत्तमस्ति तत् वयम् इदानीं तावत्पर्यन्तं वयं विवरणं कर्तुं गच्छामः चेत् एतद् वर्षं पूर्णं तस्य विवरणे एव गच्छति तेन कारणेन अहं तावद् विवरणं न करिष्यामि इदानीं शब्दस्य नित्यता अर्थस्य नित्यता तयोः सम्बन्धस्यापि नित्यता पूर्वकारिकया इदानीं वयं पठितवन्तः एतां कारिकाम् एकवारं पठित्वा वयम् अग्रे गच्छामः अग्रिमकारिकाः तिस्रः कारिकाः मिलित्वा भवन्ति तत्र मिलित्वा तस्य विवरणं करणीयमस्ति तेन कारणेन वयम् एतदेकवारं पठामः तदनन्तरम् अग्रे गच्छामः नित्या शब्दार्थसम्बन्धः तत्रां नादा महर्षिभिः सूत्राणां सानुतन्त्राणां भाष्याणां च प्रणेतृभिः तर्हि इदानीम् अग्रिमकारिकात्रयं तद् मिलित्वा अस्ति तद् मिलित्वा वयं पठामः तदनन्तरम् अद्य यावत् विवरणं भवति तावद् वयं कुर्मः अपोद्धारपदार्थाये ये चार्थाः स्थितलक्षणाः अन्वाख्येयाश्च ये शब्दा ये चापि प्रतिपादकाः कार्यकारणभावेन योग्यभावेन च स्थिताः धर्मे च प्रत्यये सम्बन्धाः साध्वसाधुषु ते लिङ्गैश्च स्वशब्दैश्च शास्त्रेऽस्मिन्नुपवर्णिताः
शास्त्रेऽस्मिन्नुपवर्णिताः स्मृत्यर्थमनुगम्यन्ते स्मृत्यर्थम् केचिदेव यथागमम्। केचिदेव पश्यतु, एतस्य अवतारिकां पश्यामः, अनन्तरं वयम् एकैकश्लोकं पुनः पश्यामः। एवं शब्दार्थसम्बन्धानां नित्यत्वे सिद्धे साधुत्वबोधनार्थं व्याकरणम् इति स्थितम्। व्याकरणस्य उद्देशः नाम किमस्ति? साधुत्वबोधनम् इति अस्ति। शब्दसाधुत्वबोधनं, तदर्थं व्याकरणम् इति स्थितम्। एवं शब्दार्थानां नित्यत्वे सिद्धे, अर्थात् नित्यत्वं पूर्वोक्तप्रकारेण प्रतिपाद्य साधुत्वबोधनार्थं व्याकरणम् इति स्थितम्। तत्र न अपशब्दबोधनद्वारा साधुशब्दाः व्याकरणेन बोधनीयाः, किन्तु साधुशब्दाः एवेति निरूपयन् अष्टपदार्थीरूपं शास्त्रशरीरम् आह त्रिभिः श्लोकैः। तर्हि तत्र अपशब्दबोधनद्वारा साधुशब्दाः व्याकरणे न बोधनीयाः, किन्तु साधुशब्दाः एव इति निरूपयन् तत्र अष्टपदार्थीरूपं शास्त्रशरीरं प्रतिपादयति। तत्र शास्त्रं, व्याकरणशास्त्रे प्रतिपाद्य विषयाः के, तदेव सरलेण उपादेन तत्र किमस्ति? किमस्ति तत्र? अपशब्दबोधनद्वारा न अपशब्दबोधनद्वारा, अपशब्दबोधनेन विना साधुशब्दाः व्याकरणेन बोधनीयाः, साधुशब्दानां बोधनं करणीयं व्याकरणेन, किन्तु साधुशब्दानामेव विवरणं करणीयं। तर्हि तस्मिन् विषये अष्टपदार्थीरूपं शास्त्रशरीरम् इति। कारणं तत्र एकैकस्य साधुशब्दस्य बहवः किं वदामः अपशब्दाः सन्ति, असाधुशब्दाः सन्ति। साधुशब्दस्यैव कारणं योग्यं। किमर्थं साधुशब्दस्य विवरणं योग्यं? साधुशब्दस्य विवरणं सरलम्, असाधुशब्दानां संख्या तु अधिका। तेन कारणेन साधुशब्दविवरणमेव सरलमिति आचार्यस्य मतं। कारणम् अधिक असाधुशब्दाः भवन्ति साधुशब्दापेक्षया। तेन सरलोपायः नाम साधुशब्दानां विवरणमेव। तर्हि व्याकरणस्य प्रयोजनं नाम सरलेन उपायेन शब्दसमुदायस्य ज्ञानकरणम् इति तस्य आशयः। तर्हि व्याकरणशास्त्रे शास्त्रशरीरं नाम किं भवति इति तत्र प्रथमकारिका। तत्र अपोद्धारपदार्थाः ये च अर्थाः स्थितलक्षणाः अन्वाख्येयाश्च ये शब्दाः ये चापि प्रतिपादकाः इति प्रथमश्लोकः। तत्र अन्वाख्येयाश्च ये शब्दाः ये चापि प्रतिपादकाः कार्यकारणभावेन योग्यभावेन च स्थिताः। अनन्तरं पुनः किं वदति? धर्मे च प्रत्यये चाङ्गं सम्बन्धसाध्व धर्मे च प्रत्यये चाङ्गं सम्बन्धसाध्वसाधुषु तैर्लिङ्गैश्च स्वशब्दैश्च शास्त्रेऽस्मिन् उपवर्णिताः स्मृत्यर्थम् अनुगम्यन्ते केचिदेव यथागमम् इति अस्ति। इति तत्र आहत्य तत्र चतस्रः कारिकाः, परन्तु प्रथमं कारिका त्रयं। ये लिङ्गैश्च स्वशब्दैश्च शास्त्रेऽस्मिन् उपवर्णिताः त्रयमस्ति। स्मृत्यर्थम् अनुगम्यन्ते केचिदेव यथागमम्। अन्वयकरणं तु मिलित्वा करणीयं भवति। तत्र पश्यतु, अन्वयं प्रथमं पश्यामः। साधुषु इत्युक्ते साधु अनन्तरम् असाधु
शब्देषु इति अर्थः। साध्वसाधुषु इत्युक्ते साधुशब्देषु असाधुशब्देषु। ये अन्वाख्येयाः अर्थात् येषां व्याख्यानं कर्तुं शक्नुमः, अर्थात् किं पदरूपेण वाक्यरूपेण च येषां किं कर्तुं शक्यते, अन्वाख्यानं कर्तुं वयं शक्नुमः ते अन्वाख्येयाः इति। अन्वाख्येयाः नाम पदवाक्यरूपाः इत्यर्थः। पदवाक्यरूपाश्च शब्दाः इत्यर्थः अन्वाख्येयाः शब्दाः। एकः प्रकारः शब्दः। तत्र शब्दः द्विधा। तत्र किम् अस्ति, अन्वाख्येयाः शब्दाः, तदनन्तरं पुनः प्रतिपादकाः शब्दाः इति शब्दः द्विविधः। अत्र प्रतिपादनविषयः शब्दस्य द्विप्रकारकत्वम्, अर्थस्य द्विप्रकारकत्वम्, तयोः सम्बन्धस्य द्विप्रकारकत्वम्, प्रयोजनं द्विप्रकारकम् इति अष्टपदार्थः। किं किमस्ति, द्विविधः शब्दः, तदनन्तरं पुनः किमस्ति, अर्थः द्विविधः, तयोः सम्बन्धः द्विविधः, प्रयोजनं द्विविधम् इति। अर्थात् शब्दद्वैविध्यम्, अर्थद्वैविध्यं, सम्बन्धः, प्रयोजनम् इति। तत्र द्वयं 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 भवति। अद्य अष्टपदार्थाः भवन्ति तत्र। तदेव वस्तुतः अत्र अष्टपदार्थीरूपम् इति आचार्यः प्रतिपादयति। तर्हि प्रथमम् अस्ति अन्वाख्येयाः शब्दाः इति। अन्वाख्येयाः शब्दाः इत्युक्ते तत्र आशयः नाम अन्वाख्येयाः शब्दाः इत्युक्ते एकस्मिन् पदे एकस्मिन् वाक्ये वयं एतत् कर्तुं शक्नुमः। तत्र पद वाक्यम् इति वयं तत्र एवं भिन्नभिन्नरूपेण दर्शयितुं यत् शक्यते, तत्रापि विशिष्टतया इदम् कर्तृकारकम्, इदं कर्मकारकम्, इदं क्रियापदम् इति एवं उदाहरणं रामः पाठशालां गच्छति, रामः पाठशालां गच्छति इति वयं वदामः चेत् वयं तस्य किं कर्तुं शक्नुमः, तस्य पदविभागादिकं दर्शयितुं शक्नुमः, तस्य अन्वाख्यानं कर्तुं वयं शक्नुमः पदवाक्यरूपेण। तर्हि तादृशशब्दाः अन्वाख्येयाः शब्दाः इति। अन्वाख्येयाः शब्दाः इति तर्हि पदवाक्यानां वयं भिन्नभिन्नत्वा दर्शयितुं शक्यते इति तद् अन्वाख्येयाः शब्दाः, ते अन्वाख्येयाः। द्वितीयप्रकारः शब्दाः नाम प्रतिपादकाः शब्दाः। प्रतिपादकाः शब्दाः, तर्हि अन्वाख्येयाः शब्दाः इत्युक्ते वस्तुतः परिनिष्ठितरूपाणि इति वदन्ति। तत्पदानि, तदनन्तरं वाक्यम् इति अन्वाख्येयं। तत्र एकवाक्ये पदच्छेदादिकं वयं कुर्मः। रामः पाठशालां गच्छति, तत्र रामः इति एकं पदं, पाठशाला इति अपरं पदं, गच्छति इति अपरं पदम् इति तद् वस्तुतः अन्वाख्येयाः। तदनन्तरं पुनः द्वितीयं किमस्ति, प्रतिपादकाः शब्दाः। प्रतिपादकाः शब्दाः इत्युक्ते एकं पदं वयं स्वीकुर्मः, तर्हि तस्मिन् पदे वयं प्रकृतिप्रत्ययविभागं कर्तुं शक्नुमः। तर्हि ते किं भवति, प्रकृतिप्रत्ययोः ज्ञानं पदज्ञानस्य कारणं भवति। प्रकृतिप्रत्ययोः ज्ञानं किं भवति, पदज्ञानस्य कारणं भवति। अर्थात् प्रत्ययाः अर्थज्ञानं प्रतिपाद्य यच्छति, प्रतिपादयन्ति। तर्हि प्रतिपाद्य अवगमयति इत्यर्थे
प्रतिपाद्य अवगमयति इत्यर्थे प्रतिपादकाः इति। यदा उदाहरणं रामशब्दः, रामः इति शब्दः, रामशब्दः इति राम इति प्रकृति, सु इति प्रत्ययः, तत्र प्रथम इति अर्थः अवगम्यते, तदनन्तरं तद् एकवचनम् इति अर्थः अवगम्यते। एतत् सर्वं प्रत्ययज्ञानेन भवति। यदि प्रत्ययज्ञानं न भवति, प्रथम एकवचनस्य प्रत्ययज्ञानं न भवति, तर्हि तस्य शब्दपदस्य ज्ञानं न भवति। यदा भवति इति शब्दः, भवति इति शब्दं श्रुत्वा वयम् अवगन्तुं शक्नुमः, तत्र तिप् प्रत्ययः अस्ति, तिप् प्रत्ययः वर्तमानकाले प्रयुज्यते, तद् एकवचनस्य अस्ति, प्रथमपुरुषस्य तदस्ति, इत्यादि इत्यादि प्रत्ययज्ञानेन किं भवति, प्रत्ययद्वारा पदज्ञानं भवति। तेन कारणेन अत्र प्रतिपादकाः इत्युक्ते कः अर्थः? प्रतिपादकाः इत्युक्ते तत्र एवमस्ति, प्रकृतिप्रत्ययरूपाः इति अर्थः। प्रतिपादकाः इत्युक्ते